ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे तत्र सर्वादौ तावत् उपादेवपूजासङ्गतिकरणमित्रकरणपथिष्विति वाच्यम् इति वार्तिकं वयं पठितवन्तः। तत्र आदित्यम् उपतिष्ठते इति उदाहरणं दृष्टं, किञ्च काव्यप्रयोगस्य एकस्य साधुत्वविमर्शः अपि कृतः। तत्र उक्तं कथं तर्हि स्तुत्यं स्तुतिभिः अर्थ्यादिभिः उपतस्थे सरस्वती इति। देवतात्वारोपात् नृपस्य देवतांशत्वाद् वा रघौ देवतात्वारोपः क्रियते। अतः देवपूजार्थः तत्र सङ्गम्यते। ततः अन्येषु अपि वार्तिके उक्तेषु अन्येषु अर्थेषु अपि क्रमशः उदाहरणानि दृष्टानि। तत्र यथा गङ्गा गङ्गा यमुनाम् उपतिष्ठते उपश्लिष्यतीत्यर्थः। रथिकानुपतिष्ठते मित्रीकरोतीत्यर्थः। पन्था सृघ्नम् उपतिष्ठते प्राप्नोतीत्यर्थः। ततः वार्तिकं पठितं वालिप्सायामिति वक्तव्यं। भिक्षुकः प्रभुम् उपतिष्ठते उपतिष्ठति वा लिप्सया उपगच्छतीत्यर्थः। ततः परं स्थाधातो विषये एव अग्रिमं सूत्रं पठितम् अकर्मकाच्च इति। उपात्तिष्ठतेः अकर्मकात् आत्मनेपदं स्यात्। भोजनकाले उपतिष्ठति भोजनकाले उपतिष्ठते सन्निहितो भवतीत्यर्थः। ततः परम् उद्दुविभ्यां तपः इति अग्रिमं सूत्रं पठितम्। उद् वि इति आभ्यां परतः तप् धातोः यदि भवति तर्हि तस्मात् आत्मनेपदप्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। उत्तपते वितपते इति उदाहरणद्वयं साधितं। दीप्यते इति तत्र अर्थः दृष्टः। अत्र पुनः किञ्चन वार्तिकं पठितं। स्वाङ्गकर्मकाच्चेति वक्तव्यम् इति। अत्र स्वम् अङ्गं स्वाङ्गम् इति भवति, न तु अद्रवं मूर्तिमत् स्वाङ्गम् इति पूर्वं पठितं यत् स्वाङ्गलक्षणं तत्। उत्तपते वितपते पाणिम् इति इतोपि उदाहरणस्य अर्थस्फुटीकरणं कृतं। पाणिस्तत्र स्वाङ्गभूतः। नेह सुवर्णम् उत्तपति सन्तापयति विलापयति वेत्यर्थः। अत्र सुवर्णस्य स्वाङ्गत्वं नास्ति, अतः आत्मनेपदं न भवति। चैत्रो मैत्रस्य पाणिम् उत्तपति सन्तापयति इत्यर्थः। अत्रापि चैत्रस्य स्वम् अङ्गं नास्ति, अपरस्य कस्यचित् अङ्गं वर्तते, अतः आत्मनेपदं न भवति। उत्तपति इति परस्मैपदमेव भवति। समीचीनम्।
ततः आङो यमः नः इति धातुः क्षन्तव्य इति सूत्रम् अस्माभिः पठितम्। अत्र सूत्रे विचारः क्रियमाणश्च अस्ति। तत्र आयच्छते आहते इति उदाहरणद्वयं साधितम्। अस्य अन्येषु अपि लकारेषु रूपाणि दृष्टानि। ततः अकर्मकात् स्वाङ्गकर्मकादित्येव इति तत्र उक्तम्। नेह परस्य शिर आहन्ति इति। ततः परं भारवेः भट्टेः च द्वयोः प्रयोगयोः साधुत्वविषये चिन्तनं ग्रन्थकारेण क्रियमाणम् अस्ति। गतपाठे अस्माभिः पठितं। तत्र आदौ शङ्का उपस्थापिता ग्रन्थकारेण एव। कथं तर्हि आजघ्ने विषम् अविलोचनस्य कथं तर्हि आजघने विषमविलोचनस्य वक्षः इति भारविः, आहध्वं मा रघूत्तमम् इति भट्टिश्च, प्रमाद एवायम् इति भागवृत्तिः। भागवृत्तिकारस्तु एतं प्रमादमेव कथयति, परन्तु व्याख्याता तु तत्र अध्याहारान्तरवशात् रूपसिद्धिं प्रतिपादयति। प्राप्य इत्यध्याहारो वा इति तत्र कथयति। एवं खलु नाम विषमविलोचनस्य वक्षः प्राप्य आजघ्ने आहध्वं नाम रघूत्तमं प्राप्य मा आहध्वम् इति तत्र एवं रीत्या अस्माभिः आत्मनेपदत्वं वक्तुं शक्यते। यतः अकर्मकात् स्वाङ्गकर्मकात् इत्येव तत्र उच्यते। एवं खलु। तत्र स्वकीयम् अङ्गं न भवति इति कृत्वा आत्मनेपदं कथम्, अपि च अकर्मकत्वं न सम्भवति सकर्मकत्वं भवति इति कृत्वा कथम् आत्मनेपदत्वम् इति तत्र शङ्का अवसराः भवन्ति। तत् प्राप्यते अध्याहारबलेन। तत्र प्रयोगयोः अत्र समर्थनं ग्रन्थकारेण एतेन क्रियमाणम् अस्ति। अत्र अन्यापि युक्तिः अथवा केचन विचाराः अत्र करिष्यन्ते। तान् वयम् अग्रे पठिष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः काः आसन् इति पठामः। परस्य शिर आहन्तीति स्वीयाङ्गकर्मकत्वाभावात् अकर्मकत्वाभावात् च नात्मनेपदं कथं तर्हि इति। स्वीयाङ्गकर्मकत्वाभावात् अकर्मकत्वाभावात् च आत्मनेपद असम्भवात् इति भावः। प्राप्येति विषमविलोचनस्य वक्षः प्राप्य आजघ्ने रघूत्तमं प्राप्य मा आहध्वमिति प्राप्तिक्रियां प्रत्येव विषमविलोचनस्य रघूत्तमस्य च कर्मतया हन्तेरकर्मकत्वात् आत्मनेपदं निर्बाधमिति भावः। यद्यपि हननक्रियां प्रति तयोरेव वस्तुतः कर्मत्वम् एवं खलु, तथापि तस्य अविवक्षितत्वात् अविवक्षितत्वात् अकर्मकत्वमेव धातोः अर्थान्तरे वृत्तेः धात्वर्थेन उपसंग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया इति अनुपदमेव वक्ष्यमाणत्वात् इति बोध्यं। नाम प्रकृते हन्धातोः कर्मणः अविवक्षितत्वं भवति। तत् कथं भवति? तद् एकया कारिकया अस्माभिः धातोरर्थान्तरे वृत्ते धात्वर्थेन उपसंहारात् प्रसिद्धेर्विवक्षातः कर्मणो कर्मिका क्रिया। नाम सकर्मकाः अपि धातवः अकर्मकाः कथं सम्पद्यन्ते इति एतस्मिन् विषये वयम् अचिरेण अस्मिन् प्रकरणे एव अग्रे पठिष्यामः इति तत्र कश्चन विशेषः
व्याख्यायाम् उक्तः एतावत् पर्यन्तः व्याख्याभागः एतावान् च विशेषः गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे षष्ठस्तत्र पाठः प्रवृत्तो भूत आत्मनेपदप्रकरणस्य। अधुना तावत् अस्मत्क्रमे आत्मनेपदप्रकरणस्यास्य सप्तमः पाठः आरब्धो भवति। तत्र अग्रे पठामः। व्याख्याता कथयति, ननु प्राप्य इति अध्याहारे प्रासादात् प्रेक्षते इत्यादिवत् पञ्चमी स्यात्। एवं खलु? नाम तत्र प्रासादात् प्रेक्षते कोऽर्थः? प्रासादम् आरुह्य प्रेक्षते, एवं खलु? तथा चेत् अत्र आहध्वम् आजघ्ने विषमविलोचनस्य वक्षः प्राप्यते उक्तं खलु? तर्हि वक्षः इति न स्यात्, वक्षसः इति स्यात् पञ्चमी। आहध्वं मा रघूत्तमं प्राप्य इति खलु उक्तं। तर्हि प्राप्य इति ल्यपः लोपे सति रघूत्तमात् इति पञ्चमी स्यात्। एवं खलु? वक्षसः रघूत्तमात् इति पञ्चमी स्यात्। कुतः? वार्तिकं कारकप्रकरणे अस्माभिः पठितं वर्तते। अतः अत्रत्यस्य विचारस्य अवगमने क्लेशः एव न स्यात्। किं वार्तिकं? ल्यब्लोपे कर्मण्यधिकरणे च व्याख्याता सौकर्यार्थं तत्रत्यम् उदाहरणमपि स्मारयन्नस्ति। किं? प्रासादात् प्रेक्षते, एवं खलु? तत्र कथं विग्रहः अथवा कथम् अर्थावबोधो भवति? नाम प्रासादम् आरुह्य प्रेक्षते, एवं खलु? कर्मणि पञ्चमी, एवम् अधिकरणपञ्चम्याः अपि तत्र उदाहरणमस्ति। आसनादुत्तिष्ठति किमपि एवमस्ति खलु? अतः प्रकृते अपि पञ्चमी स्यात् इत्यतः ल्यब्लोपे इति नाम पञ्चमी न भवति, तस्याः अपि शङ्कायाः अत्र उपायः क्रियमाणः वर्तते। तत्र अग्रे कथयति, किम् इति चेत् ल्यब्लोपे पञ्चमी इत्येतत्तु मूल्यादौ पश्यामः। ल्यब्लोपे इति ल्यब्लोपे पञ्चमीति तु ल्यबन्तं विनैव तदर्थावगतिः यत्र तद्विषयम्। सामान्येन अर्थं कथयामि। ल्यब्लोपे कर्मण्यधिकरणे च इति या पञ्चमी उच्यते सा पञ्चमी तु ल्यबन्तं विना एव तदर्थावगतिः यत्र, नाम ल्यबन्तस्य अर्थस्य अवगमनमात्रं यत्र तद्विषयं तत्रैव भवति। प्रकृते तु अवगमनं नास्ति, प्रकृतौ अध्याहारः वर्तते, अध्याहारद्वारा उपस्थितिरेव कार्यते। तदेव व्याख्याता कथयति। अत्र सूक्ष्म एव व्यत्यासः अस्ति, अतः अवधानेन अवगन्तव्यं। व्याख्याता कथयति, ल्यब्लोपे पञ्चमी इत्येतत्तु यत्र अध्याहारम् आश्रित्य ल्यबन्तार्थावगतिः तद्विषयकम्। एवम् अध्याहारः तत्रापि अस्ति एव, परन्तु नाम किं कथयति, ल्यब्लोपे पञ्चमी इत्येतत्तु यत्र अध्याहारम् आश्रित्य ल्यबन्तार्थावगतिः, नाम ल्यबन्तस्य अर्थस्य अवगमनं भवति तद्विषयकम् कथयति। अत्र तु ल्यबन्तशब्दाध्याहारान्न पञ्चमी इत्यर्थः।
प्रकृते तु ल्यबन्तशब्दस्य अध्याहारः क्रियते। हा, अध्याहारः तत्रापि अध्याहारः एव क्व नाम आसनात् प्रेक्षते, नाम आसनं प्रासादात् प्रेक्षते, नाम प्रासादम् आरुह्य प्रेक्षते, तत्रापि ल्यबन्तस्य अध्याहारः एव। किञ्च प्रकृतेपि प्राप्य इति ल्यबन्तस्य अध्याहारः एव, परन्तु तत्र ल्यबन्तस्य अर्थावगतिः भवति। प्रकृते तु ल्यबन्तशब्दस्य अध्याहारः क्रियते, नाम तत्र ल्यबन्तस्य अर्थावगमनस्य अध्याहारः क्रियते, अत्र तु ल्यबन्तस्य शब्दस्य एव अध्याहारः क्रियते इति व्यत्यासः अस्ति। अर्थशब्दयोः व्यत्यासः अस्ति। उभयत्र अस्ति अध्याहारः एव, तत्रापि अध्याहारः नाम प्रासादमारुह्य प्रेक्षते, प्रकृतेपि अध्याहारः एव, रघूत्तमं प्राप्य अथवा वक्षः प्राप्य इति। परन्तु तत्र अर्थमात्रस्य अध्याहारः, प्रकृते तु ल्यबन्तशब्दस्य अध्याहारः। अतः यत्र अर्थावगमनमात्राध्याहारः, अध्याहारद्वारा यत्र अर्थावगमनमात्रं जायमानं वर्तते तत्रैव ल्यब्लोपे पञ्चमी भवति। यत्र तु शब्दाध्याहारः क्रियमाणः अस्ति, ल्यबन्तस्य शब्दस्य अध्याहारः क्रियमाणः अस्ति इत्यर्थः, तत्र तु तत्र नाम ल्यब्लोपे पञ्चमी न भवति इति उच्यते। एवं खलु इति विशेषः अस्ति। अतः प्रकृते वक्षस् इत्यत्र अथवा तन्नाम किमित्युच्यते, रघूत्तम इति शब्दाच्च पञ्चमी इति भवति इति तु न शङ्कनीयमिति युक्त्या वार्यते इति दीक्षितीयं व्याख्यानं। भाष्यादिषु एतादृशानि व्याख्यानानि सन्ति अथवा तत्सम्मतानि इमानि सन्ति इति तु द्रष्टव्यं। यतः भट्टिः अस्ति एषः अथवा भारविः अस्ति, तस्य प्रयोगस्य साधनाय अयं यत्नः अस्ति। भारव्यादयः भाष्यकारात् पूर्वकालिकाः प्रायः न इति भाति, अथवा पूर्वसमये जाताः इति न स्यात्। भाष्ये यदि अभविष्यत् तर्हि नूनमेव मूले एव अथवा व्याख्याता वा इति भाष्ये स्पष्टं, परन्तु भाष्ये एते विचाराः न सन्ति। परन्तु आम् युक्त्या वयम् एवं प्रयोगान्तराणां सिद्धिं कर्तुं शक्नुमः इति एतादृशीम् अनुसन्धानबुद्धिम् अपि निर्माति अयं ग्रन्थकारः अध्येतॄणाम्। इदानीमग्रे पुनः अत्र विशेषः, भेत्तुम् इत्यादि तून्नन्त अध्याहारः वास्तु नाम अस्तु, नाम मया यः पक्षः एतावता उक्तः तस्मिन् पक्षे बलं प्रामाण्यम् अथवा तथा दार्ढ्यं न भाति अथवा न अङ्गीकर्तुं भवतां तत्र क्लेशः यदि अस्ति, नाम कथम् एवं रीत्या व्याख्यानं करोति, अत्र किं विनिगमकं, तर्हि उपायान्तरमपि अस्ति। कथयति भेत्तुम् इत्यादि तून्नन्त अध्याहारः वा अस्तु व्याख्यातः इति। एवञ्च ल्यब्लोपपञ्चम्या न प्रसक्तिरिति भावः अस्तु, नाम एतदेव भेत्तुमिति अध्याहारं यदि कुर्मः, कथं तर्हि पुनः तद् भारविवाक्यं भट्टिवाक्यं च पश्यामः। आजघ्ने विषमविलोचनस्य वक्षः भेत्तुं, नाम वक्षः भेत्तुम् आजघ्ने, एवं खलु। एवमेव आहध्वं मा रघूत्तमं भेत्तुं, नाम रघूत्तमं भेत्तुं मा आहध्वम् इति। तत्र भेत्तुमिति तुमुन्नन्तस्य अध्याहारः यदि क्रियते तदा ल्यब्लोपपञ्चमीप्रसङ्गः न भवत्येव, तस्याः प्रसक्तिरेव न भवति इति भावः। अतः तुमुन्नन्तस्य अत्र अध्याहारं कुर्मः। अतः तत्र अकर्मकत्वं
हननक्रियायाः एव अत्र अविवक्षितत्वात् भवति। अविवक्षितत्वात् कथं भवति इति धातोरर्थान्तरे वर्तते धात्वर्थेनोपसङ्ग्रहात् इत्यत्र पठनवेलायाम् अस्माभिः ज्ञास्यते। एवं खलु। ततः अग्रे गच्छति। आजघ्ने विषमम् इत्यत्र परिहारान्तरमाह। आजघ्ने विषमविलोचनस्य पक्षः इति खलु भारवी वाक्यं। कः परिहारः कथयति? समीपमेत्य इति वा तत्र मूले उक्तं समीपम् एत्य इति वा, नाम व्याख्याता तत्र पूरयति अध्याहारः इति शेषः, नाम अयं वा अध्याहारः कर्तव्यः। मूले तत्र भट्टिवाक्यं पश्यन्तु। विषमविलोचनस्य समीपम् एत्य तद्व्याख्याता कथयति विषमविलोचनस्य समीपमेत्य स्वीयम् एव वक्षः मल्ल इव वीरावेशात् आस्फालयाञ्चक्रे इत्यर्थः। स्वीयमेव वक्षः आजघ्ने इति वा। तर्हि कथम् अकर्मकत्वं भवति धातोः विवक्षात् इत्येव वा? कः आशयः व्याख्यातुः पश्यामः। विषमविलोचनस्य समीपम् एत्य स्वीयमेव वक्षः मल्लः इव वीरावेशात् आस्फालयाञ्चक्रे इति पूर्वमुदाहरणम् आयच्छते आहते इति खलु पठितम्। कथयति अग्रे कथयति तथा च स्वाङ्गकर्मकत्वात् आत्मनेपदं निर्बाधमिति भावः। पूर्वं किमुक्तं तत्र अकर्मकात् स्वाङ्गकर्मकादित्येव, नाम अकर्मकत्वमपि तस्य स्यात् खलु। एवं खलु। अतः समीपम् एत्य इत्यस्य परन्तु व्याख्यात्रा यथा व्याख्यानम् उच्यमानमस्ति तत् सङ्गतमस्ति वा इति तत्त्वबोधिन्यां पश्यामः। विषमविलोचनस्य समीपम् एत्य एवम् अत्र अधिकं स्पष्टं भवति। विषमविलोचनस्य समीपम् एत्य वक्षः आजघ्ने इति खलु कथयति। स्वकीयम् एव वक्षः मल्लः इव सन्तोषातिशयात् आस्फालयाञ्चक्रे इत्यर्थात् स्वाङ्गकर्मकत्वम् अस्त्येव इति भावः। स्वाङ्गकर्मकत्वे सति अकर्मकत्वमपि अस्ति एव इति। एवं खलु। अत्र भट्टी नाम भारवीकाव्यस्य एका तु नाम अत्र कः प्रसङ्गः वर्तते तदपि स्फुटं यदा ज्ञातं भवति तदा इतोपि विषयः अत्र स्फुटतां गच्छति। अतः आस्फालयाञ्चक्रे नाम तदेव विदीर्णं कृतवान् इति। समीपमेत्य स्वीयमेव वक्षः विदीर्णवान् इति। परन्तु तदेव वस्तुतः अत्र अर्जुनस्य शङ्करस्य च कश्चन प्रसङ्गः भवति। नाम शङ्करस्य समीपं गत्वा मल्ल इव स्वस्य वक्षस्थलस्य स्वयमेव विदारणं कृतवान् इति भावः। परन्तु तत्त्वबोधिन्यां यथा उक्तं खलु विषमविलोचनस्य समीपम् एत्य नाम शङ्करस्य समीपम् एत्य वक्षः आजघ्ने स्वकीयमेव वक्षः मल्ल इव सन्तोषातिशयात् आस्फालयाञ्चक्रे इत्यर्थात् स्वाङ्गकर्मकत्वमस्ति परन्तु अकर्मकत्वं कथं भवेत्? यतः पूर्वमुक्तं खलु किम् अकर्मकत्वात् स्वाङ्गकर्मकात् अकर्मकात् स्वाङ्गकर्मकात् इत्येव आङोहमयानः इति। तर्हि अविवक्षातः एव अकर्मकत्वमपि प्रतिपाद्यमानं स्यात् वा इति द्रष्टव्यं। परन्तु अविवक्षातः अकर्मकत्वं नाम यद्यपि पठिष्यते अग्रे परन्तु ईषद् वदामि अत्रैव।
देवदत्तः ओदनं पचति। ओदनम् इति कर्मणः विवक्षा नास्ति, तर्हि देवदत्तः पचति इत्येव वदामः चेत् पचधातुः अकर्मकः सम्पद्यते। परन्तु प्रकृते तु समीपमेत्येति कथ्यते खलु, नाम तस्य अर्थः अपि स्पष्टतया उच्यमानः अस्ति। विष्णुविलोचनस्य समीपम् एत्य वक्षः आजघ्ने, समीपम् एत्य वक्षः आजघ्ने। तर्हि वक्षः इति कर्म तु तत्र तिष्ठत्येव खलु, कर्मणः स्थितौ पुनः अकर्मकत्वं न सम्पद्यते खलु। देवदत्तः पचति इत्यादिषु यथा अकर्मकत्वं जायते अविवक्षया, एवं खलु, तद्वत् अत्र सङ्गतिः अस्ति वा इति चिन्तनीयमस्ति इति अहं भावयामि। वक्षः तत्र कर्मभूतम् अस्ति एव खलु, साक्षात् कथयति अपि व्याख्याता विष्णुविलोचनस्य समीपमेते स्वीयमेव वक्षः मल्ल इव वीरावेशात् आस्फालयाञ्चक्रे, न तस्य विदारणम् अथवा तस्मिन् आहननं कृतवान् इति भावः। विदारणं तु न, आहननम् इति वक्तव्यम्। अपि च अग्रे व्याख्यातरा उक्तं तथा च स्वाङ्गकर्मकत्वात् आत्मनेपदं निर्बाधम् इति भावः। स्वाङ्गकर्मकत्वे सति अकर्मकत्वमपि अपेक्षितं खलु, अकर्मकात् स्वाङ्गकर्मकादित्येव इति उच्यते। एवं खलु, अतः तदेव अहं चिन्तयामि, धातोरर्थान्तरे वृत्तेः धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेर्विवक्षातः कर्मणो क्रमिका क्रिया। परन्तु तत्र या युक्तिः मया उच्यमाना अस्ति, नाम अविवक्षातः इति यदि उच्येत, नाम अन्ये तत्र चत्वारि कारणानि उक्तानि सन्ति, तत्र अविवक्षातः इत्यपि उच्येत, तर्हि तु वक्षसः रघूत्तमस्य इत्यनयोः द्वयोः कर्मणोः अविवक्षा कर्तव्या स्यात्, ततः एव कर्मकत्वं स्यात् इति मम मतिः। अत्र विशिष्टम् अन्यथा अवगमनं भवन्तः युक्तियुक्तं प्राप्नुवन्तः सन्ति श्रोतारः यदि, तर्हि अवश्यं तदेव गृह्णन्तु। विशेषस्तु धातोरर्थान्तरे वृत्ते इत्यत्र स्फुटी भविष्यति। अस्तु, एवं तर्हि एतावता कविप्रयोगयोः समर्थनं ग्रन्थकारेण विविधप्रकारैः यत् कृतम् अस्ति तत् अस्माभिः अत्र यथामति विचारितम्। अधुना अग्रे पश्यामः। व्याख्याता तु हनस्ति च साक्षात् अत्रैव गतवान्, परन्तु कौमुद्यां ततः पूर्वमपि किञ्चन सूत्रं दृश्यते। तत् सूत्रं वयम् आदौ पठिष्यामः, ततः परमेव अग्रे पश्यामः। सूत्रं वर्तते आत्मनेपदेष्वन्यतरस्याम्। इदं समानमेव सूत्रम् अस्माभिः, नाम एवमेव दृश्यते यत् सूत्रं पूर्वं पठितं वर्तते। ह्वे इति धातोः सन्दर्भे लिप् सिच् ह्वे एभ्यः परतः चिरि प्रत्ययस्य आत्मनेपदप्रत्यये परतः विकल्पेन अनादेशः भवति इति तत्र पठितं सम्यक्। परन्तु अधुना तु भिन्नस्थले विद्यमानमिदं सूत्रं वर्तते। पश्यन्तु, द्वितीयाध्यायस्य चतुर्थे पादे यत् आत्मनेपदेष्वन्यतरस्याम् इति अस्ति तदधुना पठ्यते। तृतीयाध्यायस्य प्रथमे पादे यदात्मनेपदेष्वन्यतरस्याम् इति तु अस्माभिः पूर्वं ह्वे इति धातोः पठनवेलायां सूत्रं पठितमासीत्। भवन्तः स्मरेयुः, कदाचित् कौमुद्यां पठितमस्ति पूर्वं, परन्तु अधुना तु भिन्नः विशेषः कश्चन पठ्यमानः वर्तते। अस्तु, तत्र
अनुवृत्तिभेदात् सूत्रद्वयस्यापि अर्थः भिद्यते। अत्र पश्यामः। आत्मने पदेषु इति सप्तमी विभक्तिः भवति। सप्तमी विभक्तेः बहुवचनान्तं भवति। अन्यतरस्यामिति विकल्प द्योतकं विभक्तिप्रतिरूपकम् अव्ययं भवति। आम्, तत्र व्याख्यात्रा तु अत्र किमपि नोक्तम्, अतः अस्माभिः एव अत्र स्वयमेव अवगन्तव्यं। प्रकृते अष्टाध्याय्याम् अत्रत्यं क्रमं पश्यामश्चेत् हनो वधलिङि इत्यतः हनः वधः इति च अनुवर्तते, लुङि च इत्यतः च लुङि इति अनुवर्तते। एवं खलु? यतः तत्र आहते इत्यस्य अस्माभिः आशीर्लिङ्गं यावदेव रूपाणि उक्तानि सन्ति, भवन्तः स्मरेयुः। लुङि विशेषः वक्ष्यते इति अस्माभिः स्मारितमासीत्। तत्र मध्ये कविप्रयोगविषये उक्त्वा अधुना लुङि विशेषः उच्यमानः वर्तते। अस्तु, तर्हि एतेषां पदानाम् अत्र अनुवर्तनं भवति। अतः सूत्रार्थं मूले आह किम्? हनो वधादेशो वा लुङि आत्मनेपदेषु परेषु। विकल्पेन वधादेशः भवति हन् इत्येतस्य। कदा? लुङि परतः तत्रापि लुङः स्थाने आत्मनेपदप्रत्ययाः यदा विहिताः भवन्ति तदा। समीचीनम्। अतः तत्र आत्मने पदपक्षे वधादेशे सति आवधिष्ठ आवधिषाताम् इत्यादीनि रूपाणि भवन्ति। तद् मूले रूपद्वयं दत्तं वर्तते। वयं सर्वाणि रूपाणि कथयामः। आवधिष्ठ आवधिषाताम् आवधिषत आवधिष्ठाः आवधिषाथाम् आवधिष्ठुम् आवधिषि आवधिष्वहि आवधिष्महि। समीचीनम्। इति तु वधादेशपक्षे। विकल्पेन खलु वयं वधादेशः। अतः वधादेशाभावपक्षे इदानीम् अग्रे विशिष्टा व्यवस्था उच्यमाना अस्ति। व्याख्याता तत्र कथयति लुङि आहन् स त इति स्थिते सूत्रमारभ्यते। हनः सिच् मूलेपि अस्ति, व्याख्यात्रापि समग्रं सूत्रं लिखितमस्ति। सम्यक्। व्याख्याता कथयति कित् स्यात् इति शेषपूर्णं। नाम हन् धातोः यः सिच् विहितः तस्य कित्वं भवति, नाम कित्वारोपः क्रियते। कुतः अयमर्थः लभ्यते? कथयति च अग्रे। असंयोगाल्लिट् इत्यतः तदनुवृत्तेरिति भावः। नाम तस्मात् सूत्रात् तद् अनुवर्तते इति। इतोपि सरलतया कथयति व्याख्याता सूत्रार्थं हन् धातोः परः सिच् कित् स्यात् इति फलितम् इति अत्र अर्थः लब्धो भवति इति भावः। एवं खलु? ततः अग्रे कथयति अनुनासिकलोप इति। मूले अनुनासिकलोपः अनुदात्तोपदेशवनुत्यादीनाम् अनुनासिकलोपो झलिङ्गिति इति पठितं खलु। इति नकारलोप इति भावः। एवं किल? अतः आहत आहसाताम् आहसत खलु। सिचः कित्वे सति कित्वफलं तदेव अनुदात्तोपदेशवनुत्यादीनाम् अनुनासिकलोपो झलिङ्गिति इत्यनेन लोपः भवतु तदर्थम्। अतः अनुनासिकस्य श्रवणं न भवति अत्र। हन् इत्यत्र हन्नकारः अस्ति तस्य। अतः आहत एकवचने तत्र ह्रस्वादङ्गात् इत्यनेन लोपः भवति सकारस्य। अतः आहत द्विवचने नाम सिज्रूपस्य सकारस्य। अस्तु, द्विवचने आहसाताम् आहसत आहथाः आहसाथाम् आहध्वम् आहसि आहस्वहि आहस्महि। इमानि रूपाणि भवन्ति। लृङ्लकारः अपि अवशिष्टः खलु। तत्र आहनिष्यते आहनिष्येते आहनिष्यन्ते आहनिष्यसे आहनिष्येथे आहनिष्यध्वे आहनिष्ये आहनिष्यावहे नैव आहनिष्यावहि आहनिष्यामहि इति
इमानि रूपाणि अत्र भवन्ति। समीचीनम्। ततः अग्रे पश्यामः अधुना। इदानीं यं धातोः विषये उच्यमानः वर्तते विषयः। यम् अपरिवेषणे उपरमे परिवेषणे इति भ्वादौ चुरादौ च अयं धातुः दृश्यते। अस्तु, तत्र प्रायः लुङि एव विशेषः उच्यमानः अस्ति ग्रन्थे, सिचः कित्वम् इति उक्त्वा। एवं खलु? आङो यमः नः, ओहो एवमेवम्, आङो यमः नः इति आत्मनेपदविधायके शास्त्रे यं धातुः खलु पठितः, तस्यापि अस्माभिः आशीलिङ्गं यावदेव रूपाणि खलु दृष्टानि। इदानीं तत्र लुङि अत्रापि विशेषः अस्ति, अतः सः विशेषः अधुना उच्यमानः वर्तते इति भावः। कथयति उत् आ यं स् त् इति स्थिते सूत्रमुच्यते यमो गन्धने इति अस्ति। तत्र यमः इति पञ्चम्यन्तं, गन्धने इति सप्तम्यन्तं। व्याख्याता कथयति सिच् स्यात्, सिच् कित् स्यात् इति शेषपूर्णं। सिचः नाम अयमर्थः कुतः लभ्यते, तद् हनस्सिच् इत्यतः सिच् इत्यनुवर्तते, असंयोगात् लिट् कित् इत्यतः कित् इति च अनुवर्तते। कथयति सिचः कित्वे मकारस्य अनुदात्तोपदेशे लोपः, तदेव अत्रापि तदेव कित्करणस्य तदेव फलं। किम् अनुदात्तोपदेशो तुनोत्यादिनामनुनासिकलोपो झलिकिङ् इति। एवं खलु? अपि च वस्तुतः अस्माभिः पूर्वं लृङन्तानि नाम लृङ्लकारं यावत् सर्वाणि रूपाणि यं धातोः उक्तानि सन्ति, परन्तु गन्धने अर्थे मया अधुनैव उक्तं खलु, आशीलिङ्गं यावदेव रूपाणि उक्तानि आसन्, न तथा न, सर्वाणि अपि उक्तानि, परन्तु अत्र गन्धनार्थे यं धातोः विशेषः उच्यमानः वर्तते, अनुनासिकलोपः भवति। अतः प्रकृते तत्र सिच् कित् स्यात्, कित् फलं तदेव अनुनासिकलोपः भवति इति कथयति। गन्धनं सूचनं, परदोषाविष्करणं, सूचनम् इति वा परदोषाविष्करणम् इति वा गन्धनम् इत्युच्यते। एवं खलु? अतः प्रकृते तत्र उदा नाम तद् स्थितिका आसीत्, उत् आ यं स् त्, एवं खलु? उदायत इत्यादीनि रूपाणि अत्र लुङि भविष्यन्ति, परन्तु वयम् अत्र क्रमशः अन्यानि अपि रूपाणि द्रष्टुं शक्नुमः खलु? एवं किल? अत्र उद् अपि च आ इति उपसर्गद्वयं भवति खलु? अतः लुङः विशेषस्तु ज्ञातः, उदायत इत्यादीनि रूपाणि भविष्यन्ति, एवं खलु? परन्तु अधुना प्रकृते वयं लट आरभ्य उदु उपसर्गपूर्वकत्वादपि रूपाणि वदामः, नाम उद् आ इति एतद्द्वयपूर्वकात्। समीचीनम्। अतः तत्र आम् लटि उदायच्छते, उदायच्छेते, उदायच्छन्ते, उदायच्छसे, उदायच्छेथे, उदायच्छध्वे, उदायच्छे, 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 उदायच्छावहे, उदायच्छामहे। लिटि उदायेमे, उदायेमाते, उदायेमिरे, उदायेमिषे, उदायेमाथे, उदायेमिध्वे, उदायेमे, उदायेमिवहे, उदायेमिमहे। एवं खलु?
ततः अग्रे लटि क्षन्तव्य लुटि उदायन्ता उदायन्तारौ उदायन्तारः उदायन्तासे उदायन्तासाथे उदायन्ताद्वे उदायन्ताहे उदायन्तास्वहे उदायन्तास्महे लुटि उदायन्स्यते उदायन्सेते उदायन्स्यन्ते उदायन्ससे उदायन्सेथे उदायन्स्यद्वे उदायन्से उदायन्स्यावहे उदायन्स्यामहे लोटि उदायच्छताम् उदायच्छेताम् उदायच्छन्ताम् उदायच्छत्ता नैव उदायच्छस्व उदायच्छेताम् उदायच्छध्वम् उदायच्छै उदायच्छावहै उदायच्छामहै लङि उदायच्छता उदायच्छेताम् उदायच्छन्त उदायच्छथाः उदायच्छेताम् उदायच्छध्वम् उदायच्छे उदायच्छावहि उदायच्छामहि विधिलिङि उदायच्छेता उदायच्छेयाताम् उदायच्छेरन् उदायच्छेथाः उदायच्छेयाथाम् उदायच्छेध्वम् उदायच्छेय उदायच्छेवहि उदायच्छेमहि लुङि उदायन्सीष्ट उदायन्सीयास्ताम् उदायन्सीरन् उदायन्सीष्ठाः उदायन्सीयास्ताम् उदायन्सीढ्वम् उदायन्सीय उदायन्सीवहि उदायन्सीमहि लुङि तु अस्माभिः अधुनैव विशेषः यः दृष्टः सः बुद्धौ संस्थाप्यः यमो गन्धनेत्रेण कित्वकारणात् तत्र अनुनासिकलोपः अतः उदायता उदायसाताम् उदायसता उदायथाः उदायसाथाम् उदायसध्वम् उदायसे उदायसावहि उदायसमहि इत्यादीनि रूपाणि अत्र लुङि ज्ञातव्यानि लृङि उदायन्स्यत उदायन्स्येताम् उदायन्स्यन्त उदायन्सथाः उदायन्स्येथाम् उदायन्स्यध्वम् उदायन्से उदायन्स्यावहि उदायन्स्यामहि इति इमानि अत्र रूपाणि भवन्ति समीचीनं ततः अधुना यमोगन्धने इत्यत्र विद्यमानः विशेषः सम्पन्नः अपि च समुदाङ्भ्यो यमो ग्रन्थे उदुपसर्गपूर्वकात् यमधातोः आत्मनेपदविधानम् अत्रैव प्रकरणे अस्माभिः अग्रे पठिष्यते भवतु इदानीम् अग्रिमं सूत्रं वयं पठामः तत्र सम् इति उपसर्गपूर्वकात् गम् अपि च ऋच्छ इति धातोः आत्मनेपदविषये उच्यमानं वर्तते समोगम्यरुच्छिभ्याम् इत्यति सूत्रं मूले अपि व्याख्यायामपि तत्र अकर्मकात् इत्यनुवर्तते अकर्मकाच्च इत्यतः आत्मनेपदं नाम अनुदात्तङ्यत आत्मनेपदम् इत्यतः आत्मनेपदम् इत्येतस्य च अनुवर्तनं भवति व्याख्याता कथयति आत्मनेपदमिति शेषः अकर्मकाभ्यामित्येव इति मूले उक्तं खलु अकर्मकाभ्यामित्येव नाम सम् इति उपसर्गपूर्वकात् गम् धातोः ऋच्छ इति धातोश्च आत्मनेपदप्रत्ययः भवति परन्तु तौ अकर्मकौ एव अपेक्षितौ अकर्मकभूताभ्यामेव कथयति स्वाङ्गकर्मकाच्च इति तु निवृत्तं तत्तु नात्र सम्बध्यते इत्युक्तं यद्यपि वार्तिकद्वारा उक्तं स्वाङ्गकर्मकाच्च इति वक्तव्यं परन्तु तदुक्तमपि अधुना नास्ति अत्र तस्य निवृत्तिरभूत् इति उदाहरणं सङ्गच्छते इत्यस्ति तत्र समुसुरव गम् धातोः परतः लट् लटः त आत्मनेपदविधानं भवति खलु अतः कृत्वा इषुगमीयमाञ्छः गमि गम् इति पठितः खलु तत्र अतः छत्वं भवति तत्कारणात् तुगपि आगच्छति समः मकारस्य अनुस्वारः परसरणत्वं च भवति सङ्गच्छते सङ्गच्छेते सङ्गच्छन्ते सङ्गच्छसे सङ्गच्छेथे सङ्गच्छद्भ्यः
द्वे सङ्गच्छे सङ्गच्छावहे सङ्गच्छामहे इति लटिरूपाणि भवन्ति। व्याख्याता कथयति सङ्गतं भवति इत्यर्थः। सङ्गतं भवति इति अर्थः अस्ति। अग्रे मूले व्याख्यायां च आशिर्लिङि विशेषः उच्यमानः वर्तते। आशिर्लिङि लुङि च तं विशेषं वयं ततः प्राक्तनानि रूपाणि सर्वाणि अपि उक्त्वैव पठिष्यामः। अग्रे लिट् लकारः भवति, तत्र रूपाणि वदामः। संजग्मे संजग्माते संजग्मिरे संजग्मिषे संजग्माथे संजग्मिध्वे संजग्मे संजग्मिवहे संजग्मिमहे लोटि। संगन्ता संगन्तारौ संगन्तारः संगन्तासे संगन्तासाथे संगन्ताद्वे संगन्ताहे संगन्तास्वहे संगन्तास्महे। ततः लृडि संगंस्यते संगंस्येते संगंस्यन्ते संगंस्यसे संगंस्येथे संगंस्यध्वे संगंस्ये संगंस्यावहे संगंस्यामहे लोटि। संगच्छतां संगच्छेतां संगच्छन्तां संगच्छस्व संगच्छेतां संगच्छध्वं संगच्छै संगच्छावहै संगच्छामहै लङि। समगच्छत समगच्छेतां समगच्छन्त समगच्छथाः समगच्छेतां समगच्छध्वं समगच्छे समगच्छावहि समगच्छामहि इति इमानि रूपाणि भवन्ति विधिलिङि। संगच्छेता संगच्छेयातां संगच्छेरन् संगच्छेथाः संगच्छेयाथां संगच्छेध्वं संगच्छेया संगच्छेवहि संगच्छेमहि। समीचीनम्। इदानीम् आशिर्लिङि कश्चन विशेषः उच्यते। प्राथमिकं नाम प्रथमाध्यायस्य द्वितीयपादस्थमिदं सूत्रं भवति, तत् पश्यामः। तत्र आशिर्लिङि वयं जानीमः सम उपसर्गपूर्वात् गम् धातोः प्रकृते आत्मनेपदं सियुट् भवति, सुट् भवति, सं गम् सीय स त् इति अस्यां स्थितौ तत्र मकारस्य अनुनासिकभूतस्य लोपः अपेक्षितः। स च अनुदात्तोपदेशो अनुदात्तोपदेशोऽनतितनोत्यादीनाम् अनुनासिकलोपलिङ् इत्यनेन कर्तव्यः। तदनन्तरं परन्तु सः लोपः यः सियुट् वर्तते नाम यः वस्तुतः लिङ् प्रकृते वर्तते, लुङि अपि एषा व्यवस्था भविष्यति। यः लिङ् वर्तते सः लिङ् यदि कित्वं भजेत, तस्य कित्वा रोपार्थम् एव अग्रिमं सूत्रम् अस्माभिः पठ्यमानं वर्तते। तस्य कित्वानन्तरमेव अनुदात्तोपदेशो अनतितनोत्यादीनाम् इत्यस्य प्रवृत्तिः भविष्यति। यतः झलिक्ङिति इत्युच्यते। ततः परमेव तत्र सङ्गसेष्टा इति लक्ष्यस्य सिद्धिः तत्र भविष्यति। अतः अग्रिमं सूत्रम् एतदर्थमपेक्षितं पठामः। वागमः इत्यस्ति। वा इति अव्ययं भवति। गमः इति तु पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति इको झल् इत्यतः झल् इति लिङ्सिचावात्मनेपदेषु इत्यतः लिङ्सिचाविति असंयोगाल्लिट् इत्यतः किदिति चानुवर्तताः गमः परौ इत्यादि सूत्रार्थः द्रष्टव्यः मूले। गमः परौ झलादी लिङ्सिचौ वाकितौ स्तः इत्युच्यते। तर्हि किम् इदानीं
लङः एव सुडपि तस्यैव च सियुट् अपि विहितः खलु। टित्वात् उभयोः आगमत्वं वर्तते। यदागमन्यायेन लङः एव अवयवभूतः अयं सियुट्, अयं झलादिः अस्ति। झलादित्वात् अस्य लिङः, क्षन्तव्यं लङः न लिङः, झलादित्वात् अस्य लिङः कित्वं सम्पद्यते। अपि च विकल्पेन इत्यपि तत्र अवधानम् अस्माभिः कर्तव्यं। वा कितौ स्तः, तर्हि यस्मिन् पक्षे कित्वमस्ति तस्मिन् पक्षे एव किदाश्रितः न लोपः अपि भविष्यति। यस्मिन् पक्षे कित्वं नास्ति तस्मिन् पक्षे न लोपोऽपि न भविष्यति। अतः एकस्मिन् पक्षे अनुस्वारभूतस्य नकारस्य श्रवणं न भविष्यति, एकस्मिन् पक्षे अनुस्वारभूतस्य नकारस्य श्रवणं भविष्यति। अतः रूपद्वयम् उपलब्धं भविष्यति। अत एव मूले रूपद्वयम् उक्तमस्ति किं, सङ्गसीष्ट इति न लोपपक्षे, क्षन्तव्यः मकारस्य प्रसङ्गः अत्र एवं मकारः अनुनासिकः इति मलोपपक्षे, मलोपाभावपक्षे सङ्गंसीष्ट इत्यादीनि च रूपाणि भविष्यन्ति। समीचीनम्। अतः तत्र रूपाणि वदामः। तत्र किदुद्भावपक्षे सङ्गसीष्ट सङ्गसीयास्तान् सङ्गसीरन्, सङ्गसीष्ठाः सङ्गसीयास्तान् सङ्गसीध्वं, सङ्गसीय सङ्गसीवहि सङ्गसीमहि। किद्वत्वाभावपक्षे नाम तस्य अभावपक्षे सङ्गंसीष्ट सङ्गंसीयास्तान् सङ्गंसीरन् सङ्गंसीष्ठाः सङ्गंसीयास्तां सङ्गंसीध्वं सङ्गंसीय सङ्गंसीवहि सङ्गंसीमहि इति इमानि रूपाणि भवन्ति। समीचीनं। लुङि अपि एवमेव। यतः लिङ् सिचौ वा कितौ स्त इत्युक्तं खलु। सिचः कित्वपक्षे समगता इत्यादीनि रूपाणि, सिचः कित्वाभावपक्षे समगंस्त इत्यादीनि रूपाणि भविष्यन्ति। सम्यक्। अतः कित्वपक्षे आदौ रूपाणि कथयामि। मूले दत्तम् एकं रूपं दत्तमस्ति समगत, व्याख्यातापि कथयति किं, लुङिरूपं सिचः कित्वपक्षे अनुदात्तो वदेषु न इत्यादीनाम् इति मकारलोपे ह्रस्वादङ्गादि सिजौ लुक् नाम एकवचने इति भावः। एवं खलु। अतः कित्वपक्षे मलोपपक्षे समगता समगसातां समगसत, समगथाः समगसाथां समगध्वं समगसि समगस्वहि समगस्महि। कित्वाभावपक्षे समगंस्ता समगंसातां समगंसत, समगंस्थाः समगंसाथां समगन्ध्वं समगंसि समगंस्वहि समगंस्महि इत्यादीनि रूपाणि भवन्ति। लृङि समगंस्यते समगंस्येते समगंस्यन्ते समगंस्यसे समगंस्येथे समगंस्यध्वे समगंस्ये समगंस्यावहि समगंस्यामहि इति इमानि रूपाणि भविष्यन्ति। इति तु तत्र समो गम्युरुच्छिभ्याम् इत्येतस्मिन् सूत्रे गम् धातोः विशेषः दृष्टः आत्मनेपदसन्दर्भे। यानि ऋच्छ इति धातोः सन्दर्भे वयं पश्यामः। अयमपि धातुः पूर्वं गतीन्द्रियप्रलयमूर्तिभावेषु इत्यादिषु अर्थेषु पठितः वर्तते। सम्यक्। तत्र मूले संमृच्छते इति लटो रूपं प्रदत्तं वर्तते। व्याख्याता कथयति संमृच्छते ऋच्छगतीन्द्रियप्रलयमूर्तिभावेषु इति तौदादिकस्य रूपम्। अत्र तौदादिकस्य ऋच्छतेरेव ग्रहणं न तु ऋच्छादेशस्य इति सूचयितुं लृडन्तमप्युदाहरति। संमृच्छिष्यते एवं खलु, संमृच्छिष्यते। अतः ऋच्छादेशभूतस्य अत्र ग्रहणं न भवति इति
तत्र अर्थेः ऋच्छादेशः भवति खलु, पाघ्राद्मास्था इति। सः न, शुद्धः एव ऋच्छधातुः अत्र गृह्यते। तस्य तु लृटि रूपभेदः भवति। अर्ति अर्थात् ऋ इति धातोः, तस्य तु अरिष्यति अरिष्यतः हरिष्यन्ति इति भवन्ति। शिति परतः तस्य पाघ्राद्मा इत्यनेन ऋच्छादेशः अस्ति, ऋच्छति ऋच्छतः ऋच्छन्ति। अतः सः न, अत्र तु ऋच्छ इत्येव धातुः वर्तते इति भावः। एवं किल। अतः एतं विशेषं सूचितवान्। इदानीं प्रकृते रूपाणि आदौ वदामः। तत्र लटि संमृच्छते इति एकं रूपं दत्तं खलु। संमृच्छते, संमृच्छेते, संमृच्छन्ते, संमृच्छसे, संमृच्छेथे, संमृच्छध्वे, संमृच्छे, संमृच्छावहे, संमृच्छामहे, एवं खलु। अयम् इजादिः गुरुमाश्च इति कृत्वा आम् इति स्यात् इति न शङ्कनीयं। कुतः? तत्र निषेधः उक्तः अस्ति। अन्नृच्छः क्व इजादेश्च गुरुमतो नृच्छः। अतः लिटि अत्र तस्मान्मृदुविहलः इत्यस्यैव प्रवृत्त्या आनर्च्छे आनर्च्छाते आनर्च्छिरे तत्र सम् इत्यपि अपेक्षितः खलु, सम् उपसर्गः अपि। समानर्च्छे समानर्थ्याते समानर्च्छिरे समानर्च्छिषे समानर्थ्याथे समानर्च्छिद्वे समानर्च्छे समानर्च्छिवहे समानर्च्छिमहे इत्यादीनि रूपाणि भवन्ति। लिटि लुटि संमृच्छिता संमृच्छितारौ संमृच्छितारः संमृच्छितासे संमृच्छितासाथे संमृच्छिताद्वे संमृच्छिताहे संमृच्छितास्वहे संमृच्छितास्महे इति लुटि लृटि संमृच्छिष्यते। मूले एकं रूपं दत्तमस्ति खलु, यस्य यदादाय अस्माभिः व्याख्यायामपि चर्चा कृता। संमृच्छिष्यते संमृच्छिष्येते संमृच्छिष्यन्ते संमृच्छिष्यसे संमृच्छिष्येथे संमृच्छिष्यद्वे संमृच्छिष्ये संमृच्छिष्यावहे संमृच्छिष्यामहे। लोटि संमृच्छतां संमृच्छेतां संमृच्छन्तां संमृच्छस्व संमृच्छेतां संमृच्छध्वं संमृच्छै संमृच्छावहै संमृच्छामहै। लङि समार्च्छता समार्च्छेतां समार्च्छन्ता समार्च्छथाः समार्च्छेतां समार्च्छध्वं समार्च्छे समार्च्छे समार्च्छावहि समार्च्छामहि। विधिलिङि संमृच्छेता संमृच्छेयातां संमृच्छेरन् संमृच्छेथाः संमृच्छेयातां संमृच्छेध्वं संमृच्छेया संमृच्छेवहि संमृच्छेमहि। आशीर्लिङि संमृच्छीषीष्ठ संमृच्छीषीयास्तां संमृच्छीषीरन् संमृच्छीषीष्ठाः संमृच्छीषीयास्तां संमृच्छीषीध्वं संमृच्छीषीय संमृच्छीषीवहि संमृच्छीषीमहि। लुङि समार्च्छिष्टा समार्च्छिषातां समार्च्छिषत समार्च्छिष्ठाः समार्च्छिषातां समार्च्छिध्वं समार्च्छिषि समार्च्छिष्वहि समार्च्छिष्महि। लृङि समार्च्छिष्यता समार्च्छिष्येतां समार्च्छिष्यन्त समार्च्छिष्यथाः समार्च्छिष्येतां समार्च्छिष्यध्वं समार्च्छिष्ये समार्च्छिष्यावहि समार्च्छिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे व्याख्याता तु वार्तिकविषये कथयति। मूले किमपि उक्तमस्ति। अकर्मकाभ्यां किं ग्रामं सङ्गच्छति, सम्यक्तया गच्छति इति। अत्र अकर्मकत्वं नास्ति, एवं खलु। तर्हि सङ्गच्छते इत्यत्र अकर्मकत्वं कथम् इति चेत् तद् सर्वम् अग्रे अचिरेण पठिष्यते। आगच्छन्ति अस्ति एका कारिका धातोरर्थान्तरे वृत्ते धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया। सम्यक्। अतः तथा चेत् सङ्गच्छति इत्यादीनि एव रूपाणि भवन्ति इति भावः। सम्यक्। सङ्गच्छति इत्यादीनि रूपाणि यानि सम्भवन्ति तानि रूपाणि आदाय वयं नाम तद्रूपम् आदाय वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र तिङन्ते
आत्मनेपदप्रकरणस्यास्य अस्माकं क्रमे अयं सप्तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।